व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतवृषदैरंशुभिः प्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। साम्प्रतं स्थानेन्तरतमः इति सूत्रस्य व्याख्यानं प्रचलति। तत्र पूर्वदिने स्थानेन्तरतमः इति सूत्रस्य प्रत्याख्यान अवसरे अत्र अन्तरतमवचनं च इति वार्तिकं कात्यायनेन प्रस्तुतं। तत्र यो यस्य अंतरतमः भवति तस्य स्थाने स भवति इति रीत्या तत्र लौकिक व्यवहारादेव एतत् कार्यं सिद्धं स्यात्, तदर्थं सूत्रस्य तत्र आवश्यकता नास्ति। अतएव भाष्यकारः अन्तरतमवचनं च अशिष्यं योगश्चापि अयम् अशिष्यः कुतः स्वभावसिद्धत्वात् तद् यथा समाजेषु समासेषु समवायेषु चास्यताम् इत्युक्ते नैव कृशाः कृशैः सह आसते न पाण्डवाः पाण्डुभिः येषामेव किञ्चित् अर्थकृतम् आनन्तरे भवति तैः एव सह आसते। यथा गावः दिवसं चरितवत्यः यो यस्याः प्रसवः भवति तेन सह शेरते, तथा यानि एतानि गोयुक्तकानि संघुष्टकानि भवन्ति तानि अन्योन्यम् अपश्यन्ति शब्दं कुर्वन्ति एवं रूपेण तत्र समाहितम् आसीत्। यस्य व्याख्यानं पूर्वदिने सञ्जातम्। भाष्यकारः एतस्मिन् विषये किञ्चित् आक्षिपति। समाजे या व्यवस्था भवद्भिः दर्शिता येन अन्तरतमवचनम् अशिष्यं योगश्चायम् अशिष्यः इत्येव रूपेण एतत् सूत्रस्य प्रत्याख्यान प्रसंगः समुपस्थापितः तत् न समीचीनम्। यतोहि एवं भूतः व्यवहारः ये चेतन प्राणिनः सन्ति तेषु दृश्यते। अचेतनेषु एतादृशः व्यवहारः न भवति, परतः लोके अयं व्यवहारः स्वभावसिद्धः यः भवतः कथितः वर्तते सः शोभनः नास्ति। चेतनावस्तु तथा भवितुमर्हेत् किन्तु अचेतनावस्तु तथा न भवितुमर्हति इति कृत्वा अत्र सूत्र तत्र शब्दानां तत्र आदेशादि विषये यः विचारः ते सर्वे शब्दाः अचेतनाः, अतः अनेन व्यवहारेण तेषां सिद्धिः न भवितुमर्हति। तदर्थम् एतत् सूत्रम् आवश्यकं वर्तते। एवं रूपेण तत्र व्याख्यानं कर्तुं शक्यते। एवं तच्चेत् तावच्चेतनावत्सु एतस्य भाष्यकारः एतस्मिन् विषये तत्र अचेतनावत्सु यः व्यवहारः दृश्यते तस्य उदाहरणं प्रस्तौति। अत्र उदाहरणं त्रयं दत्तं वर्तते। प्रथमम् उदाहरणं वर्तते अचेतनेष्वपि लोष्टः क्षिप्तः बाहुवेगं गत्वा नैव तिर्यक् गच्छति नोर्ध्वम् आरोहति पृथ्वी विकार पृथ्वीमेव आगच्छति अन्तर्यतः। तत्र मृत्तिकायाः एकः लोष्टः हस्तौ आदाय यावत् सामर्थ्यं तेन सामर्थ्येन बाहुवेगेन तस्य प्रक्षेपः लोष्टस्य भवति। कियत् दूरं गच्छति सः लोष्टः यावान् बाहुवेगः भवति। अनन्तरं
तावत् दूरे गच्छति ततः सः तत्र दूरे गत्वा पुनः किं करोति? यदा बाहुवेग सामर्थ्यं तत्र स्थगितं भवति तत्रैव नीचैः पतति सः लोष्टः। किन्तु सः लोष्टः भूमौ तत्र सामान्यरूपेणैव पतति, न च तिर्यक् गच्छति, न च ऊर्ध्वम् आरोहति। किमर्थं तत्र नीचैः एव पतति भूमौ एव? यतोहि सः पृथ्वी विकारः वर्तते। पृथिव्याः एकः भागः लघुः भागः, लघुतरः भागः इति वक्तुं शक्यते। सः तत्र पृथिवीम् एव आगच्छति पृथ्वी विकारत्वात्, अतएव भाष्यकारः कथयति पृथ्वी विकारः पृथ्वीम् आगच्छति आन्तर्यतः। तो केवलम् एवं भूतः व्यवहारः चेतनेषु पृथ्वी विकार विषये पृथ्वी विषये एव नास्ति, अन्यत्रापि वर्तते। या एताः आन्तरिक्षाः सूक्ष्माः आपः तासां विकारो धूमः। तत्र अन्तरिक्षे सूक्ष्मानि जलतत्त्वानि भवन्ति, तासां विकारः कः भवति? धूमः भवति। यदा तेषां बाष्पस्वरूपं भवति अपां जलानां, तदा तत्र तस्य स्वरूपं धूमः भवति। स धूमः आकाशे निवाते आकाशे। यदा वायुः प्रचलति ततो वायुनुसारेण तत्र चेत् पूर्वतः वायुः प्रवहति तर्हि पश्चिमं प्रति धूमं गच्छति। पश्चिमे दिशि चेत् वायुः वहति तर्हि पूर्वदिशे धूमः गच्छति। एवमेव तत्र सर्वत्र बोध्यम्। तो वायु अतएव अत्र आकाशे इत्यस्य विशेषणं दत्तं वर्तते निवाते। निवाते वातरहिते, वायु प्रचलन रहिते आकाशे। यद् वायोः प्रचलनं न कदापि तत्र स्थगितं भवति, सर्वदैव चलति। किन्तु यदा किञ्चित् वेगः भवति वायौ, तदा धूमादिकं तत्र तस्मिन् भिन्ने तत्र दिशि गच्छति। चेत् पूर्वतः वायुप्रवाहः तर्हि पश्चिमां दिशां प्रति गच्छति। चेत् वायुवेगः तत्र दिग्भागतः आगच्छति तर्हि पूर्वं प्रति गच्छति धूमः। एवमेव तत्र दक्षिणतः प्रवाहे उत्तरं प्रति, उत्तरतः प्रवाहे दक्षिणं प्रति तत्र धूमः गच्छति। अतएव निवाते इत्युक्तं स धूमः आकाशे निवाते। कुत्र गच्छति? नैव तिर्यक् गच्छति, न अर्वाग् अवरोहति। न च स तत्र तिर्यक् गच्छति, न च अर्वाग् अर्थात् नीचैः गच्छति। तर्हि कुत्र गच्छति? यतोहि सः अविकारः। तो अविकारः अपएव गच्छति आन्तर्यतः। तो अपएव गच्छति आन्तर्यतः। अपएव गच्छति आन्तर्यतः। कुत्र गच्छति? अप। यतोहि स तु तत्र उपरि गच्छति। तो यतोहि तत्रापि अविकारः सः अपः एव आगच्छति आन्तर्यतः। जले एव पतति सः। तथा ज्योतिषः विकारः अर्चिः। ज्योतिषः तेजसः विकारः अर्चिः। अर्चिः नाम तत्र अग्नेः प्रज्वलन रेखा एव अर्चिः कथ्यते। स आकाशदेशे निवाते सुप्रज्वलितं नैव तिर्यक् गच्छति नारोहति ज्योतिषः विकारो ज्योतिरेव गच्छति आन्तर्यतः। तो सः तत्र अर्चिः अपि निवाते आकाशे सुप्रज्वलितं यदा भवति तदा तत्र ज्योतिः विकारः तत्र आन्तर्यतः ज्योतिर्गच्छति, ज्योतिरेव गच्छति। क्व ज्योतिः? सूर्यं। सूर्यः तत्र परमज्योतिः वर्तते, अतः उपरि एव गच्छति। सो सापि ज्वाला अग्नेः। तो एवं अचेतनेष्वपि दृश्यते यः तस्य अवयवी भवति, अवयवो वा भवति,
तं प्रत्येव गच्छति। तो अतः इत्थं न वक्तुं शक्यते यत् चेतनावत्सु एवं भूतः कश्चन व्यवहारः लोके नास्ति। फलतः अत्र यद्यपि शब्दः अचेतनः तथापि यः यस्य तत्र स्थानित्वेन तुल्यं भवति या तुल्यः भवति वर्णः सः, तो सः समान स्थानिके स्थानिनि समान स्थानिकः आदेशः स्वतः एव प्रवर्तेत अनया लोकरीत्या। तर्हि यदा लोकेनैव सिद्धं वर्तते तर्हि इदं सूत्रं तत्र न स्वीकरणीयम् इति वक्तुं शक्यते। अयम् एकः दोषः। अपरोऽपि दोषः वर्तते। व्यञ्जनस्वरव्यतिक्रमे च तत्कालप्रसङ्गः। व्यञ्जनव्यतिक्रमे स्वरव्यतिक्रमे च तत्कालता प्राप्नोति। व्यञ्जनव्यतिक्रमे इष्टम् उत्तम आन्तर्यतः अर्धमात्रिकस्य व्यञ्जनस्य अर्धमात्रिकः इक प्राप्नोति। व्यतिक्रम इत्यस्य किं तात्पर्यम्? व्यञ्जनव्यतिक्रमे स्वरव्यतिक्रमे इति तत् अत्र लिखितं वर्तते। व्यतिक्रमो नाम तस्य स्थाने कस्यचित् भिन्नस्य व्यवहारः, अयमेव व्यतिक्रमः। यदा हि यत्र अचः स्थाने तत्र हल विधीयन्ते तत्र किं भवति? तत्र स्वर व्यतिक्रमः भवति। यत्र व्यञ्जनस्य स्थाने स्वराणां विधानं भवति तत्र व्यञ्जन व्यतिक्रमः वर्तते। यथा व्यञ्जन व्यतिक्रमस्य उदाहरणम् अत्र भाष्ये दत्तं वर्तते, इष्टम् उक्तम् इति। अत्र यज धातोः उक्ता प्रत्ययः वप धातोः उक्ता प्रत्ययः, तो तस्मिन् किति तो प्रत्यये परे वचिस्वपि यजादीनां कित् च अनेन सूत्रेण अत्र संप्रसारणे पूर्वरूपे सति उक्तम् इष्टम् उक्तम् इति रूपद्वयं सिद्ध्यति। तो अत्र दोषः कः? यतो हि अत्र व्यञ्जनस्य स्थाने स्वरस्य विधानं भवति, तर्हि आन्तरतम्यात् अत्यन्तसादृश्यात् अर्धमात्रिकस्य यणः स्थाने संप्रसारणं यः इ भवति, इकारस्य स्थाने वकारस्थाने उ भवति, तस्य एकमात्रिकस्यैव तत्र विधानं स्यात्, द्विमात्रिकस्य तत्र एकमात्रिकस्य विधानं न भविष्यति। अतः इष्टम् उत्तम इत्यत्र अर्ध इकारः अर्ध उकारः एव स्यात्, एकमात्रिकः इकारः उकारो वा न भवेति इति आशयः। तो अयं दोषः भवति अत्र व्यञ्जनव्यतिक्रमे। भाष्यकारः समादधाति नैव लोके नैव वेदे अर्धमात्रिकः इगस्ति। अर्थात यणः स्थाने यः इक् भवति संप्रसारण शब्देन, तो सः अर्धमात्रिकस्य इकारस्य उकारस्य तत्र प्राप्तिरेव भवितुमर्हति। कथं? यतो हि लोके अर्थमात्रिकः इकारः अर्थमात्रिकः उकारः प्रसिद्धः एव नास्ति। तर्हि कथं स्यात्? यस्य प्रसिद्धिर्भवति स एव विधीयते। अत्र प्रसिद्धिः भवति एकमात्रिकस्य द्विमात्रिकस्य त्रिमात्रिकस्य अचः सर्वत्र प्रयोगः दृश्यते। अतः अत्र यः इक् यणः स्थाने यः इक् संप्रसारणं भवति सः एकमात्रिकः एव भवति। तत्र ये यणः सन्ति ते एकमात्रिकाः वा भवन्तु, द्विमात्रिकाः वा भवन्तु, बहुमात्रिकाः वा भवन्तु।
तत्र तु एकमात्रिकः एव इकः विधानं तत्र जायते। अतः भाष्यकारः कथयति व्यंजन व्यतिक्रमे स्वर व्यतिक्रमे तत्कालता प्राप्नोति व्यंजन व्यतिक्रमे इष्टम उत्तम। अत्र शब्दद्वयं केवलं दत्तं वर्तते, प्रयोगद्वयम् इष्टम उत्तम। इष्टम इत्यत्र यज् धातोक्ता प्रत्यय कृते सति इष्टम इति रूपं, वप बीज संताने इति धातोः अत्र ता प्रत्यय कृते सति अत्र विचारः भवति। तो तेन अत्र किं स्यात्, अत्र आन्तर्यतः अर्धमात्रिकस्य व्यञ्जनस्य स्थाने अर्धमात्रिकः तत्र इक् न भवितुमर्हति। किमर्थम्, तत्र लोके तस्य सत्तायाः अभावात्। नैव लोके नैव वेदे अर्धमात्रिकः इक् अस्ति। इक् अर्थात् इ उरिद्रि कुत्रापि अर्धमात्रिकः न भवति। कथं भूता तर्हि प्रयुक्तः वर्तते, उच्यते मात्रिकः। अत्र मात्रिकः इत्यस्य किं तात्पर्यं, योऽस्ति स भविष्यति, यः वर्तते मात्रिक एवमेव। तत्र कीदृशः तत्र वर्तते प्रयोगः, इकः मात्रिकः इक् भवति। इक् नाम इ उरिद्रि, एकमात्रिका द्विमात्रिका त्रिमात्रिका भवति। और मात्रिकस्य इकः प्रसिद्धिरेव नास्ति कुत्र, अतः तन्न भविष्यति इति तात्पर्यम्। अतः भाष्यकारः कथयति मात्रिकस्तर्हि मात्रिकः यः अस्ति स भविष्यति। यतो हि मात्रिकः वर्तते तो मात्रिकस्यैव इकः विधानं संप्रसारणत्वेन तत्र भवति इत्येव वक्तुं शक्यते। अतएव नैव लोके नैव वेदे अर्धमात्रिकः इगस्ति कस्तर्हि मात्रिकः यः अस्ति सः भविष्यति। अर्थात यस्य सत्ता वर्तते तस्यैव प्रयोगः भवितुमर्हति, यस्य सत्तैव नास्ति तस्य प्रयोगः कथं स्यात् इति तात्पर्यमागच्छति। पुनः अपि अत्र विचारः जायते स्वरव्यतिक्रमे दध्यत्र मध्वत्र कुमार्यत्र ब्रह्मबन्ध्वर्थम् एते प्रयोगाः तत्र दत्ताः सन्ति। अत्र किं स्यात्, भाष्यकारः कथयति स्वरव्यतिक्रमस्य उदाहरणविषये आन्तर्यतः मात्रिकस्य द्विमात्रिकस्य इकः मात्रिकः द्विमात्रिकः यण् प्राप्नोति। यतो हि अत्र दधिथन अत्र एक मात्रिकः इकारः, एक मात्रिकः मधुघटकः उकारः। तो अत्रापि एक मात्रिकः एव यण् स्यात् आन्तर्यतः, किन्तु भवति किं, द्विमात्रिकः यण् विधीयते। आन्तर्यतः अत्र विचारः भवति। अत्र स्वरव्यतिक्रमे दध्यत्र मध्वत्र कुमार्यत्र ब्रह्मबन्ध्वर्थम् आन्तर्यतः मात्रिकस्य द्विमात्रिकस्य इकः मात्रिकस्य इकः मात्रिकः द्विमात्रिकः यण् प्राप्नोति। अर्थात तत्र द्विमात्रिकः एकमात्रिकः द्विमात्रिकः त्रिमात्रिकः यणः विधानं स्यात्। तदा उच्यते नैव लोके नैव वेदे मात्रिकः द्विमात्रिकः त्रिमात्रिकः वा यत् स्वरूपं वर्तते तस्य वर्णस्य स नत्र प्राप्नोति। नैव हि वेदे नैव लोके न च वेदे कुत्रापि यण् एकमात्रिकः द्विमात्रिकः नास्ति, तर्हि तस्य प्रयोगः कथं स्यात्। नैव लोके नैव वेदे मात्रिकः द्विमात्रिको वा यण् अस्ति, कथं भूतः वर्तते, अर्धमात्रिकः। अतः अर्धमात्रिकस्यैव अत्र यण् विधानम् अन्यत् कार्यं यद् वर्तते तद् भवति। एवं रूपेण अत्र समाहितम्। अग्रे तत्र दूषणं प्रस्तौति ग्रन्थकारः। अक्षु च अनेक वर्णादेशेषु तत्कालता प्राप्नोति। तो ही
अत्र अक्षु च अनेक वर्णादेशेषु यथा अचाम स्थाने अनेक वर्णादेशाः तत्र प्राप्नुवन्ति कस्य विधानं स्यात् अनया रीत्या तत्कालता प्राप्नोति। अर्थात यह तस्य यन्मात्रिकः अत्र इक वर्णः वर्तन्ते तन्मात्रिकः एव तत्र यणादिकमपि भवितुमर्हति। तो इत्थं चेत् स्वीक्रियते तर्हि अपरत्र अपि हानिः वर्तते। कुत्र? इदम इष्, इदमस्थाने तत्र इष् इति आदेशः भवति। तो इष् इत्यत्र केवलं इ इत्येव अवशिष्यते, अन्यानि च प्रत्ययाः भवन्ति, अन्यान्यः प्रत्ययाः। आन्तर्यतः अर्धतृतीय मात्रिकस्य इदमः अर्धतृतीय मात्रम् इवर्णं प्राप्नोति। यत्र इकः यद् विधानं भवति यणः स्थाने तत् आन्तर्यतः अर्धतृतीय मात्रिकस्य अर्धतृतीय मात्रिकम् अर्धतृतीय मात्रिक इत्यस्य किं तात्पर्यं भवति? अर्धा तृतीया मात्रा यस्य सः अर्धतृतीय मात्रिकः। तो एवं तत्र विचारः संजातः। अर्धा तृतीया मात्रा यस्य सः अर्धतृतीय मात्रिकः। एवं भूतः कः वर्तते? इदं शब्दः वर्तते। तत्र इ इत्यस्य एका मात्रा, य घटकस्य अकारस्य सर्वस्य तत्र अत्रापि एका मात्रा, मकारस्य अर्धमात्रा, यतोहि व्यञ्जनं चार्धमात्रिकम्। तेन अत्र मकारस्य अर्धा मात्रा वर्तते व्यञ्जनत्वात्, तेन अर्धतृतीय मात्रिकः भवति अत्र इष इति। तो आन्तर्यतः अर्धतृतीय मात्रिकस्य इदमः अर्धतृतीय मात्रम् इवर्णं प्राप्नोति। अत्र इवर्णस्य प्राप्तिः भवति, अर्धतृतीय मात्रिकस्य इवर्णस्य प्राप्तिर्भवति। अत्रापि उच्यते अत्रापि दोषः नास्ति। कथं दोषः नास्ति? भाव्यमानेन सवर्णानां ग्रहणं न भवति इति एका परिभाषा वर्तते। एतस्य किं तात्पर्यं? भाव्यमानेन विधीयमानेन वर्णेन सवर्णानां ग्रहणं न भवति इत्यर्थः। अत्र भाव्यमानं किं वर्तते? अत्र भाव्यमानं वर्तते इको यणचि इति तत्र नारायणे इको यण इत्यत्र यण इति भवति। यत्र यण तत्र विचारः भवति, यत्र सम्प्रसारणं भवति तत्र सवर्णत्वेन तत्र ये भाव्यमानाः वर्णाः सन्ति तेषां सवर्णस्य ग्रहणं न भवति। यथा इदम् इषि इत्यत्र इषि यत् वर्तते तत्र विधीयमानं वर्तते, तस्मात् यणः प्रतिसन्धानं तत्र न कर्तुं शक्यते। एवं रूपेण वदति। तो भाव्यमाने सवर्णानां ग्रहणं न, एवं तत्र विचारं प्रस्तौति कश्चन। तत्र भगवान् भाष्यकारः प्रस्तौति नैष दोषः। अत्र दोषः नास्ति। भाव्यमानेन वर्णानां सवर्णानां ग्रहणं न इत्येवं न भविष्यति। अर्थात् तत्र साध्यमानेन सवर्णानां ग्रहणं न, साध्यमान स्वरूपे सत्वात् तत्सवर्णानां ग्रहणं न भवति इत्येवं न भविष्यति तद् लिखितं वर्तते। तदा उच्यते गुणवृद्ध्येच् भावेषु च। अर्थात गुणवृद्धि एज भावेषु च तत्कालता प्राप्नोति। यत्र गुणस्य विधानं भवति, यत्र च वृद्धेः विधानं भवति, यत्र च तत्र
एचः स्थाने अय अव आय आव एतेषां वर्णानां तत्र विधानं भवति। तो तत्र अयं भूतः दोषः प्राप्नोति। यथा खट्वा इन्द्रः, तो खट्वा घटकः अत्र दीर्घः अकारः, इन्द्रा घटकः यः इ वर्तते सः एकमात्रिकः वर्तते। तो उभयोः स्थाने यदा आद्गुणः इति सूत्रेण गुणः भवति तस्य कति मात्राः स्युः तत्र चेत् तत्र तु त्रयः मात्राः भवन्ति। एवं खट्वा ओदनः इति खट्वोदनः, अत्रापि खट्टः शब्दः स्त्रीत्वपक्षायां एवं तत्र खट्वा इति शब्दः भिन्नः, अत्र केवलं उदाहरणाय दत्तः वर्तते। तो अत्र अभ्युत्पन्न प्रातिपदिकत्वेन एतस्य ग्रहणं भवति। तो खट्वा उदकम् इति खट्टोदकम्, खट्वा ईशा इति खट्वेश, खट्वा ऊढः इति खट्वोढः, खट्वा एलकः इति खट्वैलकः, खट्वा ओदनः इति खट्वोदनः, स्वांग ऐतिकायनः खट्वा ऐतिकायनः खट्वैतिकायनः, खट्वा औपगवः खट्वोपगवः, आन्तर्यतः त्रिमात्र चतुर्मात्राणां स्थानिनां त्रिमात्र चतुर्मात्रा आदेशाः प्राप्नुवन्ति। किं तात्पर्यम् एतस्य? तो गुणवृद्धेज भावेषु तत्कर्ता, अर्थात् गुणस्य विधानं यत् वर्तते, वृद्धेर् विधानं यत्र वर्तते, एवं तत्र अत्र एज भावः यत्र भवति तत्र तत्कालतः प्राप्नोति। अर्थात् तत्र यावान् मात्रिकः अत्र स्थानी भवति तदपेक्षया तत्र अधिकाः अत्र शब्दाः योजनीयाः भवन्ति इति भगवता भाष्यकारस्य तात्पर्यं गुणवृद्ध्येज भावेषु च इति दत्तं वर्तते। गुणवृद्धेज भावेषु च तत्कालता प्राप्नोति। यथा तत्र गुणवृद्धेज भावेषु च तत्कालता प्राप्नोति। स खट्वा इन्द्रः खट्वोन्द्रः, अत्र दीर्घस्य प्राप्तिः, खट्वोदकं खट्वोदनम् इत्यापि दीर्घस्य प्राप्तिः, खट्वा ईशा खट्वेशा, अत्र उभयत्र दीर्घत्वं वर्तते, अस्यापि स्थितिः स्यात्। एवं ऊढा खड्वा खट्वोढा, खट्वा एलकः खट्वैलकः इत्यस्मिन् विषयेऽपि तथैव बोध्यम्। खट्वा ओदनम् एवं रूपेण तत्र तो एवं अत्र विचारः भवति यत् आन्तर्यतः त्रिमात्र चतुर्मात्राणां स्थाने त्रिमात्र चतुर्मात्राः आदेशाः प्राप्नुवन्ति। एतत् समाधानं कथं स्यात्? भाष्यकारः तत्र प्रतिपादयति अत्रापि दोषस्य वारणम् अनेन न भवितुमर्हति। तर्हि किं करणीयम्? अत्र कथं तत्र ज्ञानं वा स्यात् तथा उच्यते भगवान् भाष्यकारः नैष दोषः तपरे गुणवृद्धि, अर्थात् तपरत्वेन यस्य निर्देशः वर्तते तस्य वृद्धि संज्ञा भवति। तदा उच्यते ननु चत्तः परो यस्मात् सोऽयं तपरः इति वक्तुं शक्यते। तदा उच्यते नेत्याह तादपि परः तपरः इति रूपम् आदाय यत्र तपरः इति व्यवहारः भवति। यदि तादपि परः तपरः इत्येवम् उच्यते तर्हि रप् इहैव स्यात् यावस्तावः इत्यत्र न स्यात्। एवम् अत्रापि तादृशः विचारः आयाति। यदि तादपि परः तपरः तो हृदयो रप् इत्यनेन अप् स्यात् यवस्तवः लवः पवः अत्र यतो हि लूय लवने पूय पवने इति धातुः वर्तते, तत्र अनेन एतादृशं स्वरूपं तस्य न भवति।
अत्र प्रश्नः भवति, यतोहि अत्र भवान् अत्र कथयति यत्र स्थानिनां त्रिमात्र चतुर्मात्रा आदेशाः प्राप्नुवन्ति, तदा उच्यते अयमपि दोषः नास्ति। कथं? तपरे गुणवृद्धि विषये तत्र तपर्करणं वर्तते। तदा उच्यते न च तः परो यस्मात् सोऽयं तपरः इति रीत्या अत्र तः परो यस्मात् एवं भूतः यः कश्चन वर्णः, सः वर्णः तत्र तादृशरूपेण गृह्यते। तदा कश्चन विचारः भवितुमर्हति। भाष्यकारः कथयति नेत्यः, अर्थात तः परो यस्मात् सोऽयं तपरः केवलं एतदेव व्याख्यानो न भवति, अपितु तादपि परः तपरः इति आश्रीयते। तेन कुत्रापि दोषः न जायते। यदि तादपि परः तपरः इति एतत्स्वरूपं वर्तते, तदा हृदोरप इहैव स्यात् यवः स्तवः लवः पवः इत्यत्र न स्यात्। अर्थात यवः स्तवः इत्यत्र किं भवति? हृदोरप इस सूत्रेण अत्र अप्राप्नोति। तथैव लिखितं वर्तते हृदोरप इति इहैव स्यात् यवः स्तवः लवपच इत्यत्र न स्यात्। लवपच इत्यत्र न भविष्यति। अग्रे भाष्यकारः प्रस्तौति नैव तकारः किं तर्हि दकारः, अर्थात अयं तकारः नास्ति। अत्र तप्रस्तत्काल इति सूत्रे कस्तर्हि वर्तते? दकारः वर्तते। तो प्रश्नः भवति, यदा तकारः भवति तदा तप्रस्तत्कालस्य इति सूत्र व्यवस्थया अत्र स्थान्यादेशभावस्य निर्णयः भवति। तो अत्र तकारस्य तत्र प्रयोजनं वर्तते एव, किन्तु दकारस्य किं प्रयोजनं? कस्तर्हि दकारः उच्यते किं दकारे प्रयोजनम् इति तत्र आक्षेपस्य विषयः। भाष्यकारः समादधाति किं दकारे प्रयोजनम्, अर्थात दकारस्य तत्र प्रयोजनं किं वर्तते, किमर्थं तत्र दकारः वर्तते? तत्र प्रतिप्रश्नः भवति। अथ किं तकारे, अर्थात तकारस्य का आवश्यकता वर्तते? तकार विधानस्य किं तत्र प्रयोजनं वर्तते? तदा पुनः प्रश्नः भवति, भवान् तत्र तकार विषये चिन्तनं करोति, यत् तकारः एतादृशः भवेत्। अत्र उच्यते किं तकारे, तत्र प्रश्नः भवति, उत्तरं भवति अथ किं तकारे, तो यदि असंदेहार्थः तकारः दकारोपि अथ मुखसुखार्थः तकारः दकारोपि। एतस्य तात्पर्यं वर्तते अदेङ्गुणः वृद्धिरादैच् इति सूत्रेण अदेङ्गुणः इत्यत्र तत्र यत् गुणसंज्ञा ह्रस्वस्य अकारस्य एङ् बोध्ययोः एकार ओकारयोः तत्र भवति। तेन अत्र अयं विचारः आगतः, किन्तु अत्र भाष्यकारेण कस्यचित् अन्यस्य स्वरूपमादाय तस्मिन् विषये कथयति यदि तादपि परः तपरः हृदोरप इहैव स्यात्, अर्थात त्रयी प्रवृत्ति स्यात्। कुत्र प्रवृत्ति स्यात्? यवस्तवः। अत्र तु प्रवृत्ति भवितुमर्हति, किन्तु लवः पचः इत्यत्र न स्यात् हृदोरप। यतोहि अत्र यु धातोः स्तु धातोः हृदोरप इति सूत्रेण अत्र यदा तत्र अप प्रत्ययः भवति तेन गुणाधिकारे सृति यवस्तवः इति जायते। लवः पयः इत्यत्र न स्यात्, अत्र न भवति। एवं एतस्य प्रयोजनं तत्र दत्तं वर्तते सूत्रे।
अतएव भाष्यकारः कथयति नैष तकारः, अत्र तु तकारः अस्त्येव नहि, तर्हि कथं विशेष विशेषण भावः अत्र भवद्भिः दत्तः। तो प्रश्नः भवति कस्तर्हि वर्तते, कीदृशः वर्तते? तदा उच्यते दकारः, केवलं दकारः उच्यते। एतस्य तात्पर्यम् अनेके तत्र भिन्न भिन्न रूपेण विचारयन्ति। भाष्यकारः अपि एतस्मिन् विषये विचारं विदधाति यत् एतस्य दकारकरणस्य ये चत्वारः उपायाः दत्ताः सन्ति, आन्तर्येषः त्रिमात्र चतुर्मात्राणां स्थानिनां द्विमात्र चतुर्मात्रा आदेशाः तत्र आदेशाः स्थगिताः स्युः। अतएव प्रश्नः भवति नैष तकारः, कस्तर्हि दकारः, किं दकारे प्रयोजनं, दकारस्य किं प्रयोजनं वर्तते? प्रति प्रश्नः भवति अथ किं तकारे प्रयोजनं वर्तते? तो यदि असंदेहार्थः तकारः अथ च यदि असंदेहार्थः तकारः दकारोपि तादृशः करणीयः, तो अथ मुख सुखार्थस्तकारः दकारो तत्र कथितः वर्तते। कीदृशः तत्र स्वरूपं तस्य कीदृशं वर्तते? तो अत्र कथयति यदि असंदेहार्थकारा दकारोपि अथ मुख सुखार्थः तकारः तर्हि दकारोपि, अर्थात दकारस्य यत्र प्रयोगः भवति तत्र तकारस्य प्रयोगः भवितुमर्हति। तात्पर्यम् अग्रे तत्र विचारः भवति षड्भावे एज भावे कुर्वाते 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 एवं रूपेण तत्र दत्तं वर्तते। तो एवं अत्र किं करणीयं स्यात्? भाष्यकारः कथयति यज भावे कुर्वाते कुर्वाते कुर्वाते, यदा एच न भवति तर्हि कुर्वाते कुर्वार्थे इत्यत्र किं स्यात्? अत्र आन्तर्यतामः अन्तर्यावर्ततः, अत्र आन्तर्यतः अर्धतृतीय मात्रस्य टी संज्ञकस्य अर्धतृतीय मात्रस्य मात्रे एच प्राप्नोति। अत्र यदा अजभाव संजातः पुनरते तत्र कुर्वाते कुर्वाते इत्यत्र आन्तर्यतः अर्धतृतीय मात्रस्य टी संज्ञकस्य अर्धतृतीय मात्र एच प्राप्नोति। अर्थ कुर्वाते कुर्वाते अत्र अर्धतृतीय मात्रः आदेशः कीदृशः वर्तते? तर्हि आताम् इति आदेशः, आथाम इति आदेशः। अत्रापि तृतीया मात्रा अर्था वर्तते, तर्हि टी संज्ञकस्य अर्धतृतीय मात्रे एच प्राप्नोति। तो टी संज्ञकः या अर्धमात्रिकः कश्चन वर्तते तस्य स्थाने एच भवति। तो इत्थम् एतादृशः विचारः अत्र समागतः वर्तते सूत्रे। अपरोपि कश्चन विचारः वर्तते। भाष्यकारः कथयति भवान् इत्थं वदति यत् कुर्वाते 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 अत्र आन्तर्यतः अर्धतृतीय मात्रस्य स्थाने टी संज्ञकस्य अर्धतृतीय मात्रः एच प्राप्नोति इति भवान् कथयति, किन्तु अत्रापि दोषः तादृशः नास्ति। कथं? नैव लोके न च वेदे अर्धतृतीय मात्रः एच अस्ति। तत्र एचामपि द्वादश तेषां ह्रस्वाभावात् इति रीत्या एच वर्णाः दीर्घा भवन्ति, प्लुताः भवन्ति, न कदाचित् ह्रस्वा भवन्ति। समाध्येतोः अत्र प्रतिपादितं भगवता भाष्यकारेण नैव लोके न च वेदे अर्धतृतीय मात्रः एच अस्ति। अग्रे पुनः वार्तिकं वर्तते रिवर्णस्य गुणवृद्धि प्रसंगे सर्वप्रसंगो अविशेषात् इति वार्तिकम्।
रिवर्णस्य गुणवृद्धि प्रसंगे यदा रिवर्णस्य स्थाने गुणः भवति वृद्धिर्भावः भवति तर्हि सर्वप्रसंगः सर्वप्रसंग इत्यस्य किं तात्पर्यं सर्वे गुणवृद्धिसंज्ञकाः रिवर्णस्य स्थाने प्राप्नुवन्ति यावन्तः एवं भूताः वर्णाः सन्ति ये केवलम् अत्र विचारः भवति यत्र गुणवृद्धि प्रसंगे सर्वप्रसंग अर्थात सर्वेषां प्रसंगः प्राप्नोति सर्वे गुणाः वृद्धिसंख्या वर्तन्ते अतः रिवर्णस्य स्थाने प्राप्नुवन्ति किं कारणम् अविशेषात् अर्थात कश्चन तत्र अयमेव अण् भवति इति विचारः तादृशः नास्ति न हि कश्चित् विशेषः उपादीयते एवं जाति का गुणवृद्धि संज्ञा का रिवर्णस्य स्थाने भवति इति अनुपादीयमाने विशेषे सर्व प्रसंगः अर्थात रिवर्णस्य गुणवृद्धि प्रसंगे सर्व प्रसंग यथा तत्र रिवर्णस्य स्थाने तत्र गुणवृद्धेः यदा प्राप्ति स्वीक्रियते तर्हि किं स्यात् सर्वे गुणाः वृद्धिसंज्ञकाः रिवर्णस्य स्थाने प्राप्नुवन्तु रिवर्णस्थाने तेषां प्राप्तिः स्यात् किं कारणम् अविशेषात् इत्युक्तं वर्तते न हि कश्चित् विशेषः उपादीयते कश्चित् विशेषः अत्र न गृह्यते इत्यर्थ न स्थाप्यते एवं जातीयकः गुणवृद्धिसंज्ञकः रिवर्णस्य स्थाने तत्र रिवर्णस्थाने भवति तस्य तत्र उपादानं भवति एवं रीत्या एतादृशः विचारः सञ्जातः अत्र उच्यते अत्र किं कारणम् अविशेषात् न हि कश्चित् विशेषः उपादीयते एवं जातीय गुणवृद्धि संज्ञा रिवर्णस्थाने भवति एतादृशः कश्चन अत्र उपायः न कृतः वर्तते कस्यचित् तत्र वृद्धिर्नास्ति न तु उपजनं वर्तते न तु तत्र एवं स्वरूपं तत्र आगतं तदा अनुपादीयमाने विशेषे सर्वसंग्रहः यदा तस्य प्रयोगः एव नास्ति तर्हि सर्वप्रसंगः सर्वेषां प्रसंगः स्यात् भाष्यकारः एतस्यापि समाधानं विदधाति न वा रिवर्णस्य स्थाने रपर प्रसंगात् अवर्णस्य आनन्तर्यम् उच्यते रिवर्णस्थाने रपरस्य यदा प्रसंगः भवति तर्हि अवर्णस्य आन्तर्यम् अवर्णेन सह तस्य सादृश्यं गृह्यते केवलं सामान्य रूपेण केवल रेफस्य विसर्गे तत्र सवर्णग्राहकता न भवति अतएव न वा रिवर्णस्य स्थाने रपर प्रसंगात् अवर्णान्तस्य आन्तर्यम् न वा एष देशः किं कारणं रिवर्णस्य स्थाने रपर प्रसंगात् रिवर्णस्थाने रपरस्य प्रसंगः भवति कथम् उः स्थाने अण् प्रसज्यमानः एव रपरः भवति इत्युच्यते अत्र तादृशः व्यवहारः तत्र सञ्जातः अर्थात वर्णप्रायसूत्रे उः स्थाने यो अण् स रपरः सन्नेव प्रवर्तते इति सूत्रस्य स्वरूपं तत्र आगतं वर्तते तु स्थाने अण् प्रसज्यमानः एव रपरः भवति अप्रसज्यमानः रेफः तत्र रपरः न भवति तत्र रिवर्णस्य आन्तर्यतः रेफवतः रेफवान् अकारः एव अन्तरतमो भवति अर्थात रिवर्णस्य स्थाने आन्तर्यतः रेफवतः अर्थात रेफवान् अकारः तत्र प्रवर्तते इत्यर्थः तेन तत्कार्यं साध्यते अग्रे तत्र विचारः भवति सर्वाद् देश प्रसंगस्त्वनेकालतत्वात् यत्र अनेकाल आदेशः वर्तते तत्र अत्रापि सर्वप्रसंगः अर्थात यह अर गुणः भवति या आर वृद्धि भवति तो सा संपूर्णस्य रिवर्णस्य प्राप्नोति कथं प्राप्नोति अनेकालत्वात् अनेकाल षित सर्वस्य अनेकाल आदेश और षित आदेश संपूर्णस्य अस्थानिनः स्थाने भवति एवं तत्र प्रतिपादितवान् अत्र उच्यते
न वा अनेकाल्त्वस्य तदाश्रयत्वात् टवर्णादेशस्य अविघातः। अत्रात् अयमपि दोषः नास्ति। किं कारणम्? अनेकाल्त्वस्य तदाश्रयत्वात्। अनेकाल यः आदेशः तदाश्रये तस्य विधानं जायते। यदा ऋकारस्य स्थाने यदा भवति तदा एव अनेकाल भवति। अर् इति गुणरूपः, आर् इति वृद्धिरूपः। किन्तु यदा अत्र किमस्ति? आद्गुणः इत्यत्र वृद्धिरेच इत्यत्र एकः पूर्वपरयोः इति अधिकारः वर्तते। तो तस्य अधिकारस्य सत्त्वात् अत्र अनेकाल्त्वत्वं तस्य न भवति। अनेकाल्त्वस्य तदाश्रयत्वात् रिवर्णादेशस्य विघातो न भविष्यति। एतस्य किं तात्पर्यम्? अर्थात् अनेकाल्त्वस्य तदाश्रयत्वात् अनेकाल आदेशः भवति, तस्य आदेशः केवलं रिवर्णः भवति। तदाश्रयत्वात् रिवर्णादेशस्य विघातः न भविष्यति, रिवर्णादेशस्य तत्र विघातः न स्यात् इति एकं समाधानं दत्तं वर्तते। अपरं समाधानं वर्तते अनान्तर्यम् एव एतयोः आन्तर्यम्। कथं भूतम्? एवं स्वरूपं तत्र स्वीकृतं वर्तते। अर्थात एकस्य अंतरतमः प्रकृतिर्नास्ति, अपरस्य अंतरतमः आदेशः नास्ति। अर्थात ऋकारस्य स्थानिनः अंतरतमः प्रकृतिर्नास्ति, एवमेव अपरस्य अंतरतमः आदेशः नास्ति। अत्र अंतरतमः इत्यस्य ज्ञानाय एव अत्र स्वीकृतं वर्तते। तो एकस्य अंतरतमः प्रकृतिर्नास्ति, अपरस्य अंतरतमः आदेशः नास्ति। तर्हि किं स्यात्? एतदेव एतयोः आन्तर्यम्। अर्थात् अकारः एवं भूतः आदेशः यस्य कश्चन स्थानी नास्ति। स्थान तत्र अस्त्येव नहीं। एवं अत्र एतस्य स्वरूपं जायते। एवं आरि एवं भूते तत्र भूतौ स्थानिनौ वर्तेते यस्य स्थाने कस्यचित् आदेशस्य प्राप्तिरेव नास्ति। तो एकस्य तत्र आदेशः नास्ति, एकस्य तत्र स्वरूपं नास्ति इति कृत्वा अनयोः यत् आनन्तर्यं वर्तते तदेव आन्तर्यं स्यात्। एतस्य व्याख्यानं पूर्वदिने तत्र तस्मिन् प्रसंगे अत्र कः कस्य स्थाने भवेत् इति या चर्चा जाता, तस्मिन् समयेपि अयं विचारः पूर्वं कृतः आसीत्। तस्यैव विषये अत्रापि चिन्तनं वर्तते। अग्रे तत्र भाष्यकारः प्रतिपादयति यत् भवद्भिः आनन्तर्यमेव आन्तर्यम् इति साधितं तस्य विचारः कथं स्यात्? यतोहि स्थानेन्तरतमः इति सूत्रे यत् विचारितं वर्तते, किं विचारितं वर्तते? यत् यः तत्र स्थानी वर्तते तस्य स्थानकृत आन्तर्येण येषां ग्रहणं जायते तेषामेव भवति तस्य स्थाने भवति आदेशः, अन्यस्य स्थाने न भवति। तो अत्र कथं स्यात्? तदा भाष्यकारः कथयति संप्रयोगा नष्टाश्वदग्धरथवत्। अत्र संप्रयोगः भवति नष्टाश्वदग्धरथवत् सह संप्रयोगो भवति। यथा तव अश्वः नष्टा ममापि रथो न दग्धः इति श्रूयते यत् कश्चन द्वौ रथिनौ गच्छतः अरण्यं प्रति आखेटाय
दौर्भाग्यात् एकस्य अश्वः नष्टः, एकस्य च रथः दग्धः, एकस्य पार्श्वे यस्य रथः नष्टः रथः दग्धः तस्य पार्श्वे अश्वः अस्ति, यस्य अश्वः मृतः तस्य पार्श्वे रथः वर्तते। एवं उभौ संप्रयुज्यावहै, उभौ तत्र परस्परं विचार्य तत्र एकस्य रथस्य स्वरूपं विधाय ते तथा गच्छन्ति। एवमेव अत्र एकस्य तत्र आदेशः नास्ति, एकस्य तत्र स्थानी नास्ति, तुभयोः परस्परं स्थान्यादेशभावः सम्पद्यते। अयमेव व्यावहारिकः स्वरूप विशेषः, तस्यैव चिन्तनम् अत्र कृतं वर्तते। अतएव अत्र कथयते तवापि अंतरतमः प्रकृतिर्नास्ति, ममापि अंतरतमः आदेशः नास्ति। तवापि अर्थात आकारस्य गुण विषये, आकारस्य वृद्धि विषये अंतरतमः प्रकृतिर्नास्ति, ममापि अंतरतमः आदेशः नास्ति। ममापि अंतरतमः आदेशः नास्ति कस्य? ऋकारस्य। आरि इति समुदाय इति स्थानिनः तत्र कश्चन आदेशः नास्ति। तो अस्तु नौ संप्रयोगः, तो उभयोः स्थान्यादेशः संप्रयोगः नाम सम्बन्धः तादृशः भवति। अत्र उद्देश्य विधेय भाव रूपः सम्बन्धः, तेन तत्र कार्यं सिद्ध्यति। अत्र उच्यते, भाष्यकारः कथयति विषमः उपन्यासः, अर्थात अयं यः विचारः भवद्भिः कृतः वर्तते तस्य उपस्थापनं तर्कसंगतं नास्ति। कथं? चेतनावस्तु अर्थात प्रकरणद्वा लोके संप्रयोगो भवति। अर्थात संप्रयोग विषये कारणं किं भवति? अर्थः कारणं भवति, प्रकरणं वा कारणं भवति। तो यत्र अर्थतः संप्रयोगो वर्तते, प्रकरणात् संप्रयोगो भवति, तस्तादृशः संप्रयोगः लोकव्यवहारे भवति इति कृत्वा तत् तथा स्वीकर्तुं शक्यते। वर्णाश्च पुनः अचेतनाः, तत्र किं कृतः संप्रयोगः, कथं संप्रयोगः स्यात्? अत्र भाष्यकारः अतीव सम्यक्तया प्रतिपादयति। यद्यपि वर्णाः अचेतनाः, यत्त्वसौ प्रयुङ्क्ते सचेतनावान्, अर्थात वर्णाः स्वतः एव तत्र तत्कार्यं न विधास्यन्ति, अपितु यः तत्कार्यं विदधाति तेनैव तत्कार्यं सिद्ध्यति। एवं अत्र विचारः सञ्जातः। यद्यपि वर्णः चेतना यत्त्वसौ संप्रयुक्ते सचेतनावान्, एज वर्णयोः आदेशे अवर्णम् स्थानिनो अवर्ण प्रधानत्वात्। अग्रे तत्र विचारः भवति। एज वर्णयोः आदेशे अवर्णं प्राप्नोति, यतोहि एज वर्णेषु तत्र यथा ए इत्यत्र अकारः इकारः, ओ इत्यत्र अकारः उकारः, अय इत्यत्र अकारः ऐकारः, औ इत्यत्र अकारः उकारः, एवं रूपेण अत्र स्वरूपमेतेषां भिन्नं भिन्नं वर्तते। तर्हि स्थानिनः अवर्ण प्रधानत्वात्, यतो हि स्थानी अवर्ण प्रधानः भवति समाद्धेतोः स्थानी हि अत्र अवर्ण प्रधानः, तो अवर्ण प्रधानः स्थानी वर्तते। अतः तत्र कथम अत्र विचारः स्यात् इति तत्र शंका कृता वर्तते। भाष्य तत्र वार्तिककारः पुनः वार्तिकं प्रस्तौति। सिद्धं तु उभयान्तर्यात्, सिद्धमेतत् कथम? उभयान्तरतात्, उभयोर्यो अन्तरतमः तेन भवितव्यम्। उभयो अन्तरतमात्र किं स्यात्? तत्तादृशमेव तत्र आन्तर्यं सादृश्यम् अत्र विचारणीयं वर्तते। यत् अनान्तर्यमेव उभयो आन्तर्यं, तेन अत्र अयं विचारः भवितुमर्हति। तद्दृष्ट्या एतत् सूत्रमपि आवश्यकं सिद्ध्यति, तस्य प्रत्याख्यानं संगतं नैव जायते। एवं रूपेण एतस्मिन् सूत्रे विचारः विहितः वर्तते। तत्र यतोहि एतत् सूत्रस्य व्याख्यानं सञ्जातम्,
अपरस्य सूत्रस्य व्याख्यानस्य संज्ञा नास्ति, अतः अत्रैव विरम्यते। जयतु संस्कृतं, जयतु भारतं। सर्वेभ्यो नमः।